तद्वेदितुम् इच्छामि। ज्ञानं ज्ञेयं च केशव। इदं शरीरं कौन्तेय क्षेत्रम् इति अभिधीयते। एतत् यः वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदाः। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञो ज्ञानं यत् तज्ज्ञानं मतं मम। तत्क्षेत्रं यच्च यादृक् च यादिक्कारी यच्च यत् स च यत्र भावः च तस्मासेन मे शृणु। ऋषिभिः बहुधा गीतम् छन्दोभिः विविधैः पृथक्। ब्रह्मसूत्रपदैः चैव हेतुमद्भिः विनिश्चितैः। महाभूतानि अहंकारा बुद्धिः अव्यक्तम् एव च। इन्द्रियाणि दशेकं च पञ्च चाइन्द्रियगोचराः। इच्छा द्वेषः सुखं दुःखम् संघातः चेतना धृतिः। एतत् क्षेत्रं समासेन सविकारम् उदाहृतम्। मानित्वम् अदम्भित्वम् अहिंसा क्षान्तिः आर्जवम् आचार्योपासनम् शौचम् स्थैर्यम् आत्मविनिग्रहः। इन्द्रियार्थेषु वैराग्यम् अनहङ्काराः एव च। जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम्। असक्तिः अनभिष्वङ्गा पुत्रदार गृहादिषु। नित्यं च समचित्तत्वम्
इष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिः अव्यभिचारिणी विविक्तदेशसेवित्वम् अर्तिः जनसंसिदि अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानम् इति प्रोक्तम् अज्ञानं यत् अतः अन्यथा।